ఉత్తమ ఉత్తమచరిత్రం అష్టమో అధ్యాయ చాప్టర్ ఎట్ రక్తీజపదం ఓ ఋషియువాచే చ నిగదే దైత్యే ముండే చ వినిపాది బహుళూ సైన్యూ चैत्येश्वसुरेश्वरः तदः कोपपराधीन सेदा सुम्बप्रदा भवान् उद्योगं सर्वसैन्यानां दैत्यानां आदिदेशः अद्य सर्वबलैर्धैत्या षडशीधिरुधायुताः कम्भूनां सदुरशीधिर् निर्ध्यान्दु स्वब् स्वबलैर्वृताः कोटिवीध्यानि पञ्चाशद असुराणां कुलानि वै शतं कुलानि धौम्राणां निर्गच्छन्तु ममाज्ञया कालः दौर्हृदा मौर्या कालिकेयस्तदासुरः युद्धाय सज्जा निर्ध्यान्त् आज्ञया त्वरिता मम यद्ध्याज्ञाभ्यः सुरवदी शुम्भोभैरवशासनाः निर्जघामम महासैन्य सहस्रैर्बहुभिर्वृताः आयन्धं चण्डिघाद्दृष्ट्वा दत्सैन्यमदि जास्व नै पूरयामास धरणीगगनान्धरम् तदसिंहो महानादमतीव कृतवान् नृप घण्टास्वनेन तान्नाथ अम्बिकासो बभ्रूं हयद् धनुर्झा सिंहघण्टानां नादापूरिददिङ्मुगा निनादैर्भीषणैः काली विस्तारितानना तं निनादमुपसृध्य दैत्यस्सैन्यचतुर्दिशं देवी सिंहस्तदा काली सरोषैपरिवारिदाः एतस्मिन्नन्तरे भूप साय सुरद्विषां भवायामरसिंहानाम् अधिवीर्यबलान्विदाः तदेत्रस्य सशक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूभै चण्डिगां ययुः यस्य देवस्य यद्रूपं यदा भूषणवाघनं तद्भदेव हि तच्छक्ति हंसयुक्तविमानाग्रे साक्षसूत्र आयाधब्रह्मणः शक्तिर्ब्रह्माणद्वितिभिधीयदे माघेश्वरी वृषारूढा त्रिशूलवरधारिणी मघाकिबलया प्राप्ता चन्द्ररेखा विभूषणा कौमारीशक्तिहस्ता च मयोरवरवाघना यो दैध्यानं विहागुगरूभिणी तदैव वैष्णवीशक्ति गरुडोपरिसमस्तिधा चङ्गचक्रगदाशाङ्गखट्गहस्ताभ्यपाययौ यज्ञवाराघमतुलं रूपं व्यापिभ्रदो हरेः शक्तिस्ताभ्याययौ तत्र वाराहिं बिभ्रतीं तनुं नारसिंहे निसम्भस्य बिभ्रती सदृशं बभुः प्राप्ता तत्र षडाक्षेभ क्षिब्धनक्षत्रसम्भदीः वज्रघः स तदैवेन्द्रि गजराजोपरिस्थिता प्राप्ता सहस्रनयना यदा सक्रस्तदैव तदपरिवृस्तस्थाभिः ईशानो देवशक्तिभिः अन्यदा मसुरा शीघ्रं मम प्रीत्या गचण्डिगां तदो देवीशरीरात् विनिष्क्रान्धादिभीषणा चण्डिगाशक्तिरद्युग्रा शिवा सा शिवासदनिनाथिनी साग्रधूम्रजटिलम् ईशा नमबराजिदा दूतध्वं कच्छ भगवन् पार्श्वं शुम्भनिशुम्भयोः भ्रूगिशुम्भं निशुम्भं च दानवावधिगर्वितौ येषान्ये दानवास्तत्र युद्धाय समुपस्थिताः त्रैलोक्यमिन्थरो लभतां देवासन्धुहविर्भुजः यूयं प्रयादपादालं यदि जीवतुमिच्छत बलाबले भातदच्छेत् भवन्तो युक्तकाङ्क्षिणः तदागच्छद् द्रुभ्यन्त् यदो नियुद्धो दौध्येन तया देव्या शिव स्वयं लोके अस्मिंस् तदसाघ्यादिमागता ते विसृद्वा देव्या सर्वाज्ञातमहासुरः अमर्षा पूरिदा जग्मुर्यगाध्यायिनी स्थिता तदप्रथममेवाग्रे सरसक्तृष्ठिविष्टिभिः त्ववर्तरुत्तमशास्तां देवीममरारयः शासदान् प्रगिदान् पानान् शूलशक्तिपरश्वधान् धनुर्मुक्तैर्महेषुभिः तस्याः ग्रदस्तदा काली शूलपादविधारिधान् कड्भाङ्गपोधिदां सरिसारिन् कुर्भदीवि असरद्धदा कमण्डलु जलाक्षेप हतवीर्यान् हतौ ब्रह्माणि सागरो चत्रु येन येन स्मनादावदी माघेश्वरी त्रिशूलेन तदा चक्रेण वैष्णवी दैध्याञ्जघानकौमारी तदा सख्यादिकोभना ऐन्त्रीकुलिशपादेन सदसोद्धैद्यदानवाः पे दुर्वितारिता पृथिव्यां हृदिरौघप्रक्ष्प्रवर्षिणः तुण्डप्रकारविध्वस्ता दंष्ट्राग्रक्षदवक्षसः वाराकमूर्ध्यान्यपदं च चक्रेन च चा विदारिदाः नगैविदारिदां छान्यान् भक्षयन्धिमहासुरान् नारसिंहि ससा राजौ नादापूर्णदिगम्बरा सन्धाट्टहासय्यसुराः शिवदूद्यदूषिताः पेदुपृदुभ्यापति तांश्च तां चकाधा दशा ददा मातृगणं गृद्धं मर्धयन्तं महाशुरान् दृष्ट्वाभ्युपायैर्विविधै नेसुर्धे वारिसैनिकाः पलायनपरान् दृष्ट्वा दैध्यान् मातृगणाद्धितान् रक्तबीजो महासुरः रक्तबिन्दुर्यदा भूमौ पदत्यः स शरीरतः समुद्भदति मे दीन्यान् तत्प्रमाणो महासुरः युविदेशगदाबाणि इन्द्रशक्त्या महासुरः तदश्चैन्त्रीस्वज्रेण रक्तबीजमताडयत् कुलिसेनाहदस्यासु बहुशुश्रावसो निदं समुक्तस्तुस्ततो योता तद्रोभस्तत्पराक्रमः या वन्दपदिदास्तस्य शरीराद्रक्तबिन्दवः तावन्दपुरुषा जाता तद्वीर्य फलविघ्रमाः देशाभियुदुस्तत्र पुरुषारक्तसम्भवाः समं मातृप्रत्युघ्रं शस्त्रपादादिभीषणं पुनच्च वज्रपादेन शतमस्य शिरो यदा बवाह रक्तं ततो जाता वैष्णवी समरे सैनं सकलेनाभिजानः गदया ताडयामास ऐन्त्रीतमसुरेश्वरं वैष्णवीचक्रपिण्डस्य रुधिरस्रावसम्भवैः सहस्रसो जगद्व्याप्तं तद्भ्रमाणैर्महासुरैः शक्त्या जगानकौमारी रागी च ददासिना माघेश्वरी त्रिशूलेन रक्तबीजं महासुरम् सहसाभिगदया दैत्य सर्वये वागनत्पृदक् मातृकोपसमाविष्टो रक्तबीजो महासुरः तस्याहदस्य हदस्य बहुधा शक्तिशूलादिभिर्भुवि पपादयो वै रक्तौ तेनासंसदसोऽसुरः तैः सासुराश्रुक्सम्बुधैरसुरैः सकलं जगद् व्याप्तमासीत्तदो देवा भयमाभयमाजघ्नुरुत्तमं तान् विषन्नान् सुरान् दृष्ट्वा चण्डिका प्रागसध्वरम् उवाचकालीं चामुण्डे विस्तीर्णं वदनं कुरु मत्स्रबादसम्भूतान् रक्तबिन्दोन्महासुरान् रक्तबिन्दो प्रदीच्वं भक्तरेणानवेघिना भक्षयन्ती सररणे तदुद्बन्धान्महासुरान् क्षयं दैत्य क्षीणरक्तो घमिष्यति वक्ष्यमाणास्तया सोघ्र नो भक्ष्यमाणास्त्वया सोघ्रान् सोद्भ्यन्ति शाभरे तदां तदांत्वा युद्युत्वात तां तदो देवी शूलेनाभिगादनं मुघेन कालिजगृहे रक्तबीजस्य सोनिधम् तदोसौभाजकानादकदयादत्र शण्डिघां न सा स्यावेधनां चक्रे कदा पादोल्भिघामभि तस्याहदस्य हदस्य देहात् बहुशुस्रावसोनिदं यतस्तदस्तत्वेण शाम्मुण्डा सम्प्रतीच्छति मुखे समुद्गदा ये यस्या रक्तबाधान्मखासुरः तां चकादादशामुण्डा पपौदस्य सशोनितं देवी शूलेन वज्रेण भाणैरसिभिरुष्टिभिः जगानरक्तबीजं तं चामुण्डा पीतशोनितं शबबाधमहीपृष्ठे सत्रसङ्गसमाहदः निरक्तश्च मही रक्तबीजो महासुरः तदस्ते हर्षमदुलम् अवाभूस्तृदशानुर्भा तेषामातृगणो जातो ननर्दशृङ्गमदोद्ध जय जय श्री देवी सावन्निहे मन्वन्तरे अध्याय अष्टमोऽध्यायसम्पूर्णम्